CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 49 परिशिष्टम् 1। अस्य पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। अत्र QR कोड् मध्ये पाठसम्बद्धाम् अन्यां सामग्रीं प्राप्नुमः। शब्दरूपाणि अजन्ताः अर्थात् अच् अर्थात् स्वराः, स्वरवर्णाः अन्ते येषां ते अजन्ताः। पुल्लिङ्गशब्दाः अकारान्तः पुल्लिङ्गशब्दाः। अकारान्तः देवः अर्थात् द धन ए धन व धन अ। अत्र अन्तिमवर्णः अ अतः अकारान्तः इति। अकारान्तः पुल्लिङ्गः देवशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा देवः देवौ देवाः। द्वितीया देवं देवौ देवान्। तृतीया देवेन देवाभ्यां देवैः। चतुर्थी देवाय देवाभ्यां देवेभ्यः। पंचमी देवात् देवाभ्यां देवेभ्यः। षष्ठी देवस्य देवयोः देवानां। सप्तमी देवे देवयोः देवेषु। संबोधनं हे देव हे देवौ हे देवाः। एवं बाल भीम शिव कृष्ण हस्त पाद इत्यादयः अर्थात् सर्वेषाम् अकारान्त पुल्लिङ्गशब्दानां देवरूपवत् रूपाणि भवन्ति। अकारान्तः पुल्लिङ्गः रामशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा रामः रामौ रामाः। द्वितीया रामं रामौ रामान्। तृतीया रामेण रामाभ्यां रामैः। चतुर्थी रामाय रामाभ्यां रामेभ्यः। पंचमी रामात् रामाभ्यां रामेभ्यः। षष्ठी रामस्य रामयोः रामाणां। सप्तमी रामे रामयोः रामेषु। संबोधनं हे राम हे रामौ हे रामाः। एवं हर कर शर शिक्षकः वृक्ष चषक इत्यादयः। इकारान्तः पुल्लिङ्गशब्दाः। इकारान्तः कवि अर्थात् क धन अ धन व धन इ। अत्र अन्तिमवर्णः इ अतः इकारान्तः इति। इकारान्तः पुल्लिङ्गः कविशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा कविः कवी कवयः। द्वितीया कविं कवी कवीन्। तृतीया कविना कविभ्यां कविभिः। चतुर्थी कवये कविभ्यां कविभ्यः। पंचमी कवेः कविभ्यां कविभ्यः। षष्ठी कवेः कव्योः कवीनां। सप्तमी कवौ कव्योः कविषु। संबोधनं हे कवे हे कवि हे कवयः। एवं मुनि रवि कपि विधि अग्नि इत्यादयः। इकारान्तः पुल्लिङ्गः हरिशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा हरिः हरी हरयः। द्वितीया हरिं हरी हरीन्। तृतीया हरिणा हरिभ्यां हरिभिः। चतुर्थी हरये हरिभ्यां हरिभ्यः। पंचमी हरेः हरिभ्यां हरिभ्यः। षष्ठी हरेः हर्योः हरीणां। सप्तमी हरौ हर्योः हरिषु। संबोधनं हे हरे हे हरी हे हरयः। एवं गिरि अरि ऋषि इत्यादयः। पृष्ठसङ्ख्या 50 उकारान्ताः पुल्लिङ्गशब्दाः। उकारान्तः शम्भु अर्थात् श धन म धन भ धन उ। अत्र अन्तिमवर्णः उ अतः उकारान्तः इति। उकारान्तः पुल्लिङ्गः शम्भुशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं।
प्रथमा शम्भुः शम्भू शम्भवः, द्वितीया शम्भुं शम्भू शम्भून्, तृतीया शम्भुना शम्भुभ्यां शम्भुभिः, चतुर्थी शम्भवे शम्भुभ्यां शम्भुभ्यः, पंचमी शम्भोः शम्भुभ्यां शम्भुभ्यः, षष्ठी शम्भोः शम्भवोः शम्भूनां, सप्तमी शम्भौ शम्भवोः शम्भुषु। संबोधनम्: हे शम्भो, हे शम्भू, हे शम्भवः। एवं मनु, वायु, पशु, ऋतु, शिशु, भानु, विष्णु इत्यादयः। उकारान्तः पुल्लिङ्गः गुरुशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा गुरुः गुरु गुरवः, द्वितीया गुरुं गुरु गुरून्, तृतीया गुरुणा गुरुभ्यां गुरुभिः, चतुर्थी गुरवे गुरुभ्यां गुरुभ्यः, पंचमी गुरोः गुरुभ्यां गुरुभ्यः, षष्ठी गुरोः गुर्वोः गुरूणां, सप्तमी गुरौ गुर्वोः गुरुषु। संबोधनम्: हे गुरो, हे गुरु, हे गुरवः। एवं तरु, रिपु, प्रभु, इक्षु, शत्रु इत्यादयः। ऋकारान्ताः पुल्लिङ्गशब्दाः। ऋकारान्तः पित्रे अर्थात् प धन इ धन त धन रि। अत्र अन्तिमवर्णः रि, अतः ऋकारान्तः इति। ऋकारान्तः पुल्लिङ्गः पितृशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा पिता पितरौ पितरः, द्वितीया पितरं पितरौ पितॄन्, तृतीया पित्रा पितृभ्यां पितृभिः, चतुर्थी पित्रे पितृभ्यां पितृभ्यः, पंचमी पितुः पितृभ्यां पितृभ्यः, षष्ठी पितुः पित्रोः पितॄणां, सप्तमी पितरि पित्रोः पितृषु। संबोधनम्: हे पितः, हे पितरौ, हे पितरः। एवं भ्रातृ, जामातृ इत्यादयः। ऋकारान्तः पुल्लिङ्गः नेतृशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा नेता नेतारौ नेतारः, द्वितीया नेतारं नेतारौ नेत्रीन्, तृतीया नेत्रा नेतृभ्यां नेतृभिः, चतुर्थी नेत्रे नेतृभ्यां नेतृभ्यः, पंचमी नेतुः नेतृभ्यां नेतृभ्यः, षष्ठी नेतुः नेत्रोः नेतॄणां, सप्तमी नेतरि नेत्रोः नेतृषु। संबोधनम्: हे नेतः, हे नेतारौ, हे नेतारः। एवं कर्तृ, धातृ, नप्तृ इत्यादयः। पृष्ठसंख्या 150-100। स्त्रीलिङ्गशब्दाः। आकारान्ताः स्त्रीलिङ्गशब्दाः। आकारान्तः माला म धन आ धन ल धन आ। अत्र अन्तिमवर्णः आ, अतः आकारान्तः इति। आकारान्तः स्त्रीलिङ्गः मालाशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा माला माले मालाः, द्वितीया मालां माले मालाः, तृतीया मालया मालाभ्यां मालाभिः, चतुर्थी मालायै मालाभ्यां मालाभ्यः, पंचमी मालायाः मालाभ्यां मालाभ्यः, षष्ठी मालायाः मालयोः मालानां, सप्तमी मालायां मालयोः मालासु। संबोधनम्: हे माले, हे माले, हे मालाः। एवं सीता, सुधा, लता, गीता, राधा, विद्या इत्यादयः। आकारान्तः स्त्रीलिङ्गः रमाशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा रमा रमे रमाः, द्वितीया रमां रमे रमाः, तृतीया रमया रमाभ्यां रमाभिः,
चतुर्थी रमायै रमाभ्यां रमाभ्यः। पंचमी रमायाः रमाभ्यां रमाभ्यः। षष्ठी रमायाः रमयोः रमाणां। सप्तमी रमायां रमयो रमासु। संबोधनम हे रमे हे रमे हे रमाः। एवं क्षमा कक्षा रेखा रक्षा शिक्षा इत्यादयः इकारान्ताः स्त्रीलिङ्गशब्दाः। इकारान्तः मते अर्थात् म धन अ धन त धन इ। अत्र अन्तिमवर्णः इ, अतः इकारान्तः इति। इकारान्तः स्त्रीलिङ्गः मतिशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा मतिः मती मतयः। द्वितीया मतिं मती मतीः। तृतीया मत्या मतिभ्यां मतिभिः। चतुर्थी मत्यै अथवा मतये मतिभ्यां मतिभ्यः। पंचमी मत्याः अथवा मतेः मतिभ्यां मतिभ्यः। षष्ठी मत्याः अथवा मतेः मत्योः मतीनां। सप्तमी मत्यां अथवा मतौ मत्योः मतिषु। संबोधनम हे मते हे मती हे मतयः। इकारान्तः स्त्रीलिङ्गः कीर्तिशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा कीर्ति कीर्तयः। द्वितीया कीर्तिं कीर्ति कीर्तिः। तृतीया कीर्त्या कीर्तिभ्यां कीर्तिभिः। चतुर्थी कीर्त्यै अथवा कीर्तये कीर्तिभ्यां कीर्तिभ्यः। पंचमी कीर्त्याः कीर्तेः कीर्तिभ्यां कीर्तिभ्यः। षष्ठी कीर्त्याः अथवा कीर्तेः कीर्त्योः कीर्तीनां। सप्तमी कीर्त्यां अथवा कीर्तौ कीर्त्योः कीर्तिषु। संबोधनम हे कीर्ते हे कीर्ति हे कीर्तयः। एवं बुद्धि रुचि शुचि श्रुति स्मृति भक्ति रीति स्तुति जाति भूमि गति स्थिति रति कृति प्रीति नीति मूर्ति युवति प्रकृति पंक्ति रात्रि शक्ति इत्यादयः। पृष्ठ संख्या 250 ईकारान्ताः स्त्रीलिङ्गशब्दाः। ईकारान्तः नदी अर्थात् न धन अ धन द धन ई। अत्र अन्तिमवर्णः ई, अतः ईकारान्तः इति। ईकारान्तः स्त्रीलिङ्गः नदीशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा नदी नद्यौ नद्यः। द्वितीया नदीं रिपीट नदीं नद्यौ नदीः। तृतीया नद्या नदीभ्यां नदीभिः। चतुर्थी नद्यै नदीभ्यां नदीभ्यः। पंचमी नद्याः नदीभ्यां नदीभ्यः। षष्ठी नद्याः नद्योः नदीनां। सप्तमी नद्यां नद्योः नदीषु। संबोधनम हे नद हे नद्यौ हे नद्यः। एवं देवी नटी गोपी पत्नी सखी जननी वाणी भगिनी युवती लेखनी अंगुली इत्यादयः। ईकारान्तः स्त्रीलिङ्गः गौरीशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा गौरी गौर्यौ गौर्यः। द्वितीया गौरीं गौर्यौ गौरीः। तृतीया गौर्या गौरीभ्यां गौरीभिः। चतुर्थी गौर्यै गौरीभ्यां गौरीभ्यः। पंचमी गौर्याः गौरीभ्यां गौरीभ्यः। षष्ठी गौर्याः गौर्योः गौरीणां। सप्तमी गौर्यां गौर्योः गौरीषु। संबोधनम हे गौरी हे गौर्यौ हे गौर्यः। एवं नारी नगरी पुत्री धात्री कर्त्री वक्त्री ज्ञात्री इत्यादयः।
उकारान्तः स्त्रीलिङ्गशब्दाः। उकारान्तः अर्थात् धेनु, धन ए, धन न, धन उ। अत्र अन्तिमवर्णः उ, अतः उकारान्तः इति। उकारान्तः स्त्रीलिङ्गः धेनुशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा धेनुः, धेनु, धेनवः। द्वितीया धेनुं, धेनु, धेनूः। तृतीया धेन्वा, धेनुभ्यां, धेनुभिः। चतुर्थी धेन्वै अथवा धेनवे, धेनुभ्यां, धेनुभिः। चतुर्थी धेन्वै अथवा धेनवे, धेनुभ्यां, धेनुभ्यः। पंचमी धेन्वाः अथवा धेनोः, धेनुभ्यां, धेनुभ्यः। षष्ठी धेन्वाः अथवा धेनोः, धेन्वोः, धेनूनां। सप्तमी धेनौ अथवा धेन्वां, धेन्वोः, धेनुषु। संबोधनम् हे धेनो, हे धेनू, हे धेनवः। एवं रज्जु, चंचु, रेणु इत्यादयः। ऋकारान्तः मात्रे अर्थात् म, धन आ, धन त, धन रि। अत्र अन्तिमवर्णः रि, अतः ऋकारान्तः इति। ऋकारान्तः स्त्रीलिङ्गः, मातृशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा माता, मातरौ, मातरः। द्वितीया मातरं, मातरौ, मात्रीः। तृतीया मात्रा, मातृभ्यां, मातृभिः। चतुर्थी मात्रे, मातृभ्यां, मातृभ्यः। पंचमी मातुः, मातृभ्यां, मातृभ्यः। षष्ठी मातुः, मात्रो, मातॄणां। सप्तमी मातरि, मात्रोः, मातृषु। संबोधनं हे मातः, हे मातरौ, हे मातरः। एवं स्वस्रि, दुहित्री, ननाद्रि, यात्री इत्यादयः। पृष्ठसङ्ख्या 53-शतोत्तरशतम्। नपुंसकलिङ्गशब्दाः। अकारान्ताः नपुंसकलिङ्गशब्दाः। अकारान्तः फल अर्थात् फ, धन अ, धन ल, धन अ। अत्र अन्तिमवर्णः अ, अतः अकारान्तः इति। अकारान्तः नपुंसकलिङ्गः फल शब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा फलं, फले, फलानि। द्वितीया फलं, फले, फलानि। तृतीया फलेन, फलाभ्यां, फलैः। चतुर्थी फलाय, फलाभ्यां, फलेभ्यः। पंचमी फलात्, फलाभ्यां, फलेभ्यः। षष्ठी फलस्य, फलयोः, फलानां। सप्तमी फले, फलयोः, फलेषु। संबोधनं हे फल, हे फले, हे फलानि। एवं वन, धन, ज्ञान, नयन, पुस्तक, उद्यान, वातायन, सोपान, बीज इत्यादयः। अकारान्तः नपुंसकलिङ्गः मित्रशब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा मित्रं, मित्रे, मित्राणि। द्वितीया मित्रं, मित्रे, मित्राणि। तृतीया मित्रेण, मित्राभ्यां, मित्रैः। चतुर्थी मित्राय, मित्राभ्यां, मित्रेभ्यः। पंचमी मित्रात्, मित्राभ्यां, मित्रेभ्यः। षष्ठी मित्रस्य, मित्रयोः, मित्राणां। सप्तमी मित्रे, मित्रयोः, मित्रेषु। संबोधनं हे मित्र, हे मित्रे, हे मित्राणि। एवं चक्र, चित्र, पत्र, मंदिर, नेत्र, वस्त्र, पुष्प, गृह, नगर, द्वार इत्यादयः। सर्वनाम शब्दाः। पुल्लिंग शब्दाः। दकारान्तः सर्वनाम तद् शब्दः। विभक्तिः एकवचनं, द्विवचनं, बहुवचनं। प्रथमा सः, तौ, ते। द्वितीया तं, तौ, तान्। तृतीया तेन, ताभ्यां, तहे। चतुर्थी तस्मै, ताभ्यां, तेभ्यः। पंचमी तस्मात्, ताभ्यां, तेभ्यः। षष्ठी तस्य, तयोः, तेषां। सप्तमी तस्मिन्, तयो, तेषु। दकारान्तः सर्वनाम एतद् शब्दः। विभक्तिः
एकवचनं द्विवचनं बहुवचनं। प्रथमा एषः एतौ एते, द्वितीया एतम् एतौ एतान्, तृतीया एतेन एताभ्याम् एतैः, चतुर्थी एतस्मै एताभ्याम् एतेभ्यः, पंचमी एतस्मात् एताभ्याम् एतेभ्यः, षष्ठी एतस्य एतयोः एतेषां, सप्तमी एतस्मिन् एतयोः एतेषु। पृष्ठ संख्या 54 मकारान्तः सर्वनाम किं शब्दः? विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा कः कौ के, द्वितीया कं कौ कान्, तृतीया केन काभ्यां कहे, चतुर्थी कस्मै काभ्यां केभ्यः, पंचमी कस्मात् काभ्यां केभ्यः, षष्ठी कस्य कयोः केषां, सप्तमी कस्मिन् कयोः केषु। स्त्रीलिङ्गशब्दाः। दकारान्तः सर्वनाम तत्शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा सा ते ताः, द्वितीया तां ते ताः, तृतीया तया ताभ्यां ताभिः, चतुर्थी तस्यै ताभ्यां ताभ्यः, पंचमी तस्याः ताभ्यां ताभ्यः, षष्ठी तस्याः तयोः तासां, सप्तमी तस्यां तयोः तासु। दकारान्तः सर्वनाम एतत् शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा एषा एते एताः, द्वितीया एताम् एते एताः, तृतीया एतया एताभ्याम् एताभिः, चतुर्थी एतस्यै एताभ्याम् एताभ्यः, पंचमी एतस्याः एताभ्याम् एताभ्यः, षष्ठी एतस्याः एतयोः एतासां, सप्तमी एतस्याम् एतयोः एतासु। मकारान्तः सर्वनाम किं शब्दः? विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा का के काः, द्वितीया कां के काः, तृतीया कया काभ्यां काभिः, चतुर्थी कस्यै काभ्यां काभ्यः, पंचमी कस्याः काभ्यां काभ्यः, षष्ठी कस्याः कयोः कासां, सप्तमी कस्यां कयोः कासु। पृष्ठ संख्या 55 नपुंसकलिङ्गशब्दाः। दकारान्तः सर्वनाम तत्शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा तत् ते तानि, द्वितीया तत् ते तानि, तृतीया तेन ताभ्यां तैः, चतुर्थी तस्मै ताभ्यां तेभ्यः, पंचमी तस्मात् ताभ्यां तेभ्यः, षष्ठी तस्य तयोः तेषां, सप्तमी तस्मिन् तयोः तेषु। दकारान्तः सर्वनाम एतत् शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा एतत् एते एतानि, द्वितीया एतत् एते एतानि, तृतीया एतेन एताभ्याम् एतैः, चतुर्थी एतस्मै एताभ्याम् एतेभ्यः, पंचमी एतस्मात् एताभ्याम् एतेभ्यः, षष्ठी एतस्य एतयोः एतेषां, सप्तमी एतस्मिन् एतयोः एतेषु। मकारान्तः सर्वनाम किं शब्दः? विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा किं के कानि, द्वितीया किं के कानि, तृतीया केन काभ्यां कहे, चतुर्थी कस्मै काभ्यां केभ्यः, पंचमी कस्मात् काभ्यां केभ्यः, षष्ठी कस्य कयोः केषां, सप्तमी कस्मिन् कयोः केषु। दकारान्तः सर्वनाम अस्मत् शब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा अहम् आवां वयं, द्वितीया माम् आवाम् अस्मान्, तृतीया मया आवाभ्याम् अस्माभिः, चतुर्थी मह्यम् आवाभ्याम् अस्मभ्यं, पंचमी मत् आवाभ्याम् अस्मत्, षष्ठी
मम आवयोः अस्माकं सप्तमी मयि आवयोः अस्मासु। दकारान्तः सर्वनाम युष्मत् शब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा त्वं युवां यूयं, द्वितीया त्वां युवां युष्मान्, तृतीया त्वया युवाभ्यां युष्माभिः, चतुर्थी तुभ्यं युवाभ्यां युष्मभ्यं, पंचमी त्वत् युवाभ्यां युष्मत्, षष्ठी तव युवयोः युष्माकं, सप्तमी त्वयि युवयोः युष्मासु। इति परिशिष्टम् एकं समाप्तम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माण सहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माण सहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।